ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवम् उपास्महे। अकारान्तः पुल्लिङ्गः रामशब्दः। अकारान्तः पुल्लिङ्गः रामशब्दः। अकारान्तः पुल्लिङ्गः रामशब्दः। प्रथमा विभक्तिः। प्रथमा विभक्तिः। प्रथमा विभक्तिः। रामः रामौ रामाः। रामः रामौ रामाः। रामः रामौ रामाः। द्वितीया विभक्तिः। द्वितीया विभक्तिः। द्वितीया विभक्तिः। रामं रामौ रामान्। रामं रामौ रामान्। रामं रामौ रामान्। तृतीया विभक्तिः। तृतीया विभक्तिः। तृतीया विभक्तिः। रामेण रामाभ्यां रामैः। रामेण रामाभ्यां रामैः। रामेण रामाभ्यां रामैः। चतुर्थी विभक्तिः। चतुर्थी विभक्तिः। चतुर्थी विभक्तिः। रामाय रामाभ्यां रामेभ्यः। रामाय रामाभ्यां रामेभ्यः। रामाय रामाभ्यां रामेभ्यः। पञ्चमी विभक्तिः। पञ्चमी विभक्तिः। पञ्चमी विभक्तिः। रामात् रामाभ्यां रामेभ्यः। रामात् रामाभ्यां रामेभ्यः। रामात् रामाभ्यां रामेभ्यः। षष्ठी विभक्तिः। षष्ठी विभक्तिः। षष्ठी विभक्तिः। रामस्य रामयोः रामाणां। रामस्य रामयोः रामाणां। रामस्य रामयोः रामाणां। सप्तमी विभक्तिः। सप्तमी विभक्तिः। सप्तमी विभक्तिः। रामे रामयोः रामेषु। रामे रामयोः रामेषु। रामे रामयोः रामेषु। सम्बोधनप्रथमा। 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 हे राम हे रामौ हे रामाः। हे राम हे रामौ हे रामाः। हे राम हे रामौ हे रामाः। अकारान्तः पुल्लिङ्गः देवशब्दः। अकारान्तः पुल्लिङ्गः देवशब्दः। अकारान्तः पुल्लिङ्गः देवशब्दः। प्रथमा विभक्तिः। प्रथमा विभक्तिः। प्रथमा विभक्तिः। देवः देवौ देवाः। देवः देवौ देवाः। देवः देवौ देवाः। द्वितीया विभक्तिः। द्वितीया विभक्तिः। द्वितीया विभक्तिः। देवं देवौ देवान्। देवं देवौ देवान्। देवं देवौ देवान्। तृतीया विभक्तिः। तृतीया विभक्तिः। तृतीया विभक्तिः। देवेन देवाभ्यां देवैः। देवेन देवाभ्यां देवैः।
देवेन देवाभ्यां देवैः चतुर्थी विभक्तिः चतुर्थी विभक्तिः चतुर्थी विभक्तिः देवाय देवाभ्यां देवेभ्यः देवाय देवाभ्यां देवेभ्यः देवाय देवाभ्यां देवेभ्यः पंचमी विभक्तिः पंचमी विभक्तिः पंचमी विभक्तिः देवात् देवाभ्यां देवेभ्यः देवात् देवाभ्यां देवेभ्यः देवात् देवाभ्यां देवेभ्यः षष्ठी विभक्तिः षष्ठी विभक्तिः षष्ठी विभक्तिः देवस्य देवयोः देवानां देवस्य देवयोः देवानां देवस्य देवयोः देवानां सप्तमी विभक्तिः सप्तमी विभक्तिः सप्तमी विभक्तिः देवे देवयोः देवेषु देवे देवयोः देवेषु देवे देवयोः देवेषु संबोधनप्रथमा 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 हे देव हे देवौ हे देवाः हे देव हे देवौ हे देवाः हे देव हे देवौ हे देवाः इकारान्तः पुल्लिङ्गः हरिशब्दः इकारान्तः पुल्लिङ्गः हरिशब्दः इकारान्तः पुल्लिङ्गः हरिशब्दः प्रथमा विभक्तिः प्रथमा विभक्तिः प्रथमा विभक्तिः हरिः हरि हरयः हरिः हरि हरयः हरिः हरि हरयः द्वितीया विभक्तिः द्वितीया विभक्तिः द्वितीया विभक्तिः हरिं हरि हरीन् हरिं हरि हरीन् हरिं हरि हरीन् तृतीया विभक्तिः तृतीया विभक्तिः तृतीया विभक्तिः हरिणा हरिभ्यां हरिभिः हरिणा हरिभ्यां हरिभिः हरिणा हरिभ्यां हरिभिः चतुर्थी विभक्तिः चतुर्थी विभक्तिः चतुर्थी विभक्तिः हरये हरिभ्यां हरिभ्यः हरये हरिभ्यां हरिभ्यः हरये हरिभ्यां हरिभ्यः पंचमी विभक्तिः पंचमी विभक्तिः पंचमी विभक्तिः हरेः हरिभ्यां हरिभ्यः हरेः हरिभ्यां हरिभ्यः हरेः हरिभ्यां हरिभ्यः षष्ठी विभक्तिः षष्ठी विभक्तिः षष्ठी विभक्तिः हरेः हर्योः हरीणां हरेः हर्योः हरीणां हरेः हर्योः हरीणां सप्तमी विभक्तिः सप्तमी विभक्तिः सप्तमी विभक्तिः हरौ हर्योः हरिषु हरौ हर्योः हरिषु हरौ हर्योः हरिषु संबोधनप्रथमा संबोधनप्रथमा संबोधनप्रथमा
हे हरे हे हरि हे हरयः हे हरे हे हरि हे हरयः हे हरे हे हरि हे हरयः। इकारान्तः पुल्लिङ्गः कविशब्दः इकारान्तः पुल्लिङ्गः कविशब्दः इकारान्तः पुल्लिङ्गः कविशब्दः। प्रथमा विभक्तिः प्रथमा विभक्तिः प्रथमा विभक्तिः कविः कवि कवयः कविः कवि कवयः कविः कवि कवयः। द्वितीया विभक्तिः द्वितीया विभक्तिः द्वितीया विभक्तिः कविं कवि कवीन् कविं कवि कवीन् कविं कवि कवीन्। तृतीया विभक्तिः तृतीया विभक्तिः तृतीया विभक्तिः कविना कविभ्यां कविभिः कविना कविभ्यां कविभिः कविना कविभ्यां कविभिः। चतुर्थी विभक्तिः चतुर्थी विभक्तिः चतुर्थी विभक्तिः कवये कविभ्यां कविभ्यः कवये कविभ्यां कविभ्यः कवये कविभ्यां कविभ्यः। पंचमी विभक्तिः पंचमी विभक्तिः पंचमी विभक्तिः कवेः कविभ्यां कविभ्यः कवेः कविभ्यां कविभ्यः कवेः कविभ्यां कविभ्यः। षष्ठी विभक्तिः षष्ठी विभक्तिः षष्ठी विभक्तिः कवेः कव्योः कवीनां कवेः कव्योः कवीनां कवेः कव्योः कवीनां। सप्तमी विभक्तिः सप्तमी विभक्तिः सप्तमी विभक्तिः कवौ कव्योः कविषु कवौ कव्योः कविषु कवौ कव्योः कविषु। संबोधन प्रथमा संबोधन प्रथमा संबोधन प्रथमा हे कवे हे कवि हे कवयः हे कवे हे कवि हे कवयः हे कवे हे कवि हे कवयः। उकारान्तः पुल्लिङ्गः गुरुशब्दः उकारान्तः पुल्लिङ्गः गुरुशब्दः उकारान्तः पुल्लिङ्गः गुरुशब्दः। प्रथमा विभक्तिः प्रथमा विभक्तिः प्रथमा विभक्तिः गुरुः गुरु गुरवः गुरुः गुरु गुरवः गुरुः गुरु गुरवः। द्वितीया विभक्तिः द्वितीया विभक्तिः द्वितीया विभक्तिः गुरुं गुरु गुरून् गुरुं गुरु गुरून् गुरुं गुरु गुरून्। तृतीया विभक्तिः तृतीया विभक्तिः तृतीया विभक्तिः गुरुणा गुरुभ्यां गुरुभिः गुरुणा गुरुभ्यां गुरुभिः गुरुणा गुरुभ्यां गुरुभिः। चतुर्थी विभक्तिः चतुर्थी विभक्तिः चतुर्थी विभक्तिः गुरवे गुरुभ्यां गुरुभ्यः
गुरवे गुरुभ्यां गुरुभ्यः गुरवे गुरुभ्यां गुरुभ्यः पंचमी विभक्तिः पंचमी विभक्तिः पंचमी विभक्तिः गुरोः गुरुभ्यां गुरुभ्यः गुरोः गुरुभ्यां गुरुभ्यः गुरोः गुरुभ्यां गुरुभ्यः षष्ठी विभक्तिः षष्ठी विभक्तिः षष्ठी विभक्तिः गुरोः गुर्वोः गुरूणां गुरोः गुर्वोः गुरूणां गुरोः गुर्वोः गुरूणां सप्तमी विभक्तिः सप्तमी विभक्तिः सप्तमी विभक्तिः गुरौ गुर्वोः गुरुषु गुरौ गुर्वोः गुरुषु गुरौ गुर्वोः गुरुषु संबोधनप्रथमा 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 हे गुरो हे गुरु हे गुरवः हे गुरो हे गुरु हे गुरवः हे गुरो हे गुरु हे गुरवः उकारान्तः पुल्लिङ्गः भानुशब्दः उकारान्तः पुल्लिङ्गः भानुशब्दः उकारान्तः पुल्लिङ्गः भानुशब्दः प्रथमा विभक्तिः प्रथमा विभक्तिः प्रथमा विभक्तिः भानुः भानु भानवः भानुः भानु भानवः भानुः भानु भानवः द्वितीया विभक्तिः द्वितीया विभक्तिः द्वितीया विभक्तिः भानुं भानु भानून् भानुं भानु भानून् भानुं भानु भानून् तृतीया विभक्तिः तृतीया विभक्तिः तृतीया विभक्तिः भानुना भानुभ्यां भानुभिः भानुना भानुभ्यां भानुभिः भानुना भानुभ्यां भानुभिः चतुर्थी विभक्तिः चतुर्थी विभक्तिः चतुर्थी विभक्तिः भानवे भानुभ्यां भानुभ्यः भानवे भानुभ्यां भानुभ्यः भानवे भानुभ्यां भानुभ्यः पंचमी विभक्तिः पंचमी विभक्तिः पंचमी विभक्तिः भानोः भानुभ्यां भानुभ्यः भानोः भानुभ्यां भानुभ्यः भानोः भानुभ्यां भानुभ्यः षष्ठी विभक्तिः षष्ठी विभक्तिः षष्ठी विभक्तिः भानोः भान्वोः भानूनां भानोः भान्वोः भानूनां भानोः भान्वोः भानूनां सप्तमी विभक्तिः सप्तमी विभक्तिः सप्तमी विभक्तिः भानौ भान्वोः भानुषु भानौ भान्वोः भानुषु भानौ भान्वोः भानुषु संबोधनप्रथमा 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 हे भानो हे भानु हे भानवः
हे भानु हे भानु हे भानवः हे भानु हे भानु हे भानवः ऋकारान्तः पुल्लिङ्गः पितृशब्दः ऋकारान्तः पुल्लिङ्गः पितृशब्दः ऋकारान्तः पुल्लिङ्गः पितृशब्दः प्रथमा विभक्तिः प्रथमा विभक्तिः प्रथमा विभक्तिः पिता पितरौ पितरः पिता पितरौ पितरः पिता पितरौ पितरः द्वितीया विभक्तिः द्वितीया विभक्तिः द्वितीया विभक्तिः पितरं पितरौ पितॄन् पितरं पितरौ पितॄन् पितरं पितरौ पितॄन् तृतीया विभक्तिः तृतीया विभक्तिः तृतीया विभक्तिः पित्रा पितृभ्यां पितृभिः पित्रा पितृभ्यां पितृभिः पित्रा पितृभ्यां पितृभिः चतुर्थी विभक्तिः चतुर्थी विभक्तिः चतुर्थी विभक्तिः पित्रे पितृभ्यां पितृभ्यः पित्रे पितृभ्यां पितृभ्यः पित्रे पितृभ्यां पितृभ्यः पञ्चमी विभक्तिः पञ्चमी विभक्तिः पञ्चमी विभक्तिः पितुः पितृभ्यां पितृभ्यः पितुः पितृभ्यां पितृभ्यः पितुः पितृभ्यां पितृभ्यः षष्ठी विभक्तिः षष्ठी विभक्तिः षष्ठी विभक्तिः पितुः पित्रोः पितॄणां पितुः पित्रोः पितॄणां पितुः पित्रोः पितॄणां सप्तमी विभक्तिः सप्तमी विभक्तिः सप्तमी विभक्तिः पितरि पित्रोः पितृषु पितरि पित्रोः पितृषु पितरि पित्रोः पितृषु संबोधन प्रथमा संबोधन प्रथमा संबोधन प्रथमा हे पितः हे पितरौ हे पितरः हे पितः हे पितरौ हे पितरः हे पितः हे पितरौ हे पितरः ऋकारान्तः पुल्लिङ्गः धातृशब्दः ऋकारान्तः पुल्लिङ्गः धातृशब्दः ऋकारान्तः पुल्लिङ्गः धातृशब्दः प्रथमा विभक्तिः प्रथमा विभक्तिः प्रथमा विभक्तिः धाता धातारौ धातारः धाता धातारौ धातारः धाता धातारौ धातारः द्वितीया विभक्तिः द्वितीया विभक्तिः द्वितीया विभक्तिः धातारं धातारौ धातॄन् धातारं धातारौ धातॄन् धातारं धातारौ धातॄन् तृतीया विभक्तिः तृतीया विभक्तिः तृतीया विभक्तिः धात्रा धातृभ्यां धातृभिः धात्रा धातृभ्यां धातृभिः धात्रा धातृभ्यां धातृभिः चतुर्थी विभक्तिः चतुर्थी विभक्तिः चतुर्थी विभक्तिः
धात्रे धातृभ्यां धातृभ्यः धात्रे धातृभ्यां धातृभ्यः धात्रे धातृभ्यां धातृभ्यः पंचमी विभक्तिः पंचमी विभक्तिः पंचमी विभक्तिः धातुः धातृभ्यां धातृभ्यः धातुः धातृभ्यां धातृभ्यः धातुः धातृभ्यां धातृभ्यः षष्ठी विभक्तिः षष्ठी विभक्तिः षष्ठी विभक्तिः धातुः धात्रोः धातॄणां धातुः धात्रोः धातॄणां धातुः धात्रोः धातॄणां सप्तमी विभक्तिः सप्तमी विभक्तिः सप्तमी विभक्तिः धातरि धात्रोः धातृषु धातरि धात्रोः धातृषु धातरि धात्रोः धातृषु संबोधन प्रथमा संबोधन प्रथमा संबोधन प्रथमा हे धातः हे धातारौ हे धातारः हे धातः हे धातारौ हे धातारः हे धातः हे धातारौ हे धातारः ऐकारान्तः पुल्लिङ्गः रैशब्दः ऐकारान्तः पुल्लिङ्गः रैशब्दः ऐकारान्तः पुल्लिङ्गः रैशब्दः प्रथमा विभक्तिः प्रथमा विभक्तिः प्रथमा विभक्तिः राः रायौ रायः राः रायौ रायः राः रायौ रायः द्वितीया विभक्तिः द्वितीया विभक्तिः द्वितीया विभक्तिः रायं रायौ रायः रायं रायौ रायः रायं रायौ रायः तृतीया विभक्तिः तृतीया विभक्तिः तृतीया विभक्तिः राया राभ्यां राभिः राया राभ्यां राभिः राया राभ्यां राभिः चतुर्थी विभक्तिः चतुर्थी विभक्तिः चतुर्थी विभक्तिः राये राभ्यां राभ्यः राये राभ्यां राभ्यः राये राभ्यां राभ्यः पंचमी विभक्तिः पंचमी विभक्तिः पंचमी विभक्तिः रायः राभ्यां राभ्यः रायः राभ्यां राभ्यः रायः राभ्यां राभ्यः षष्ठी विभक्तिः षष्ठी विभक्तिः षष्ठी विभक्तिः रायः रायोः रायां रायः रायोः रायां रायः रायोः रायां सप्तमी विभक्तिः सप्तमी विभक्तिः सप्तमी विभक्तिः रायि रायोः रासु रायि रायोः रासु रायि रायोः रासु संबोधन प्रथमा संबोधन प्रथमा संबोधन प्रथमा हे राः हे रायौ हे रायः हे राः हे रायौ हे रायः हे राः हे रायौ हे रायः
ओकारान्तः पुल्लिङ्गः गोशब्दः ओकारान्तः पुल्लिङ्गः गोशब्दः ओकारान्तः पुल्लिङ्गः गोशब्दः प्रथमा विभक्तिः प्रथमा विभक्तिः प्रथमा विभक्तिः गौः गावौ गावः गौः गावौ गावः गौः गावौ गावः द्वितीया विभक्तिः द्वितीया विभक्तिः द्वितीया विभक्तिः गां गावौ गाः गां गावौ गाः गां गावौ गाः तृतीया विभक्तिः तृतीया विभक्तिः तृतीया विभक्तिः गवा गोभ्यां गोभिः गवा गोभ्यां गोभिः गवा गोभ्यां गोभिः चतुर्थी विभक्तिः चतुर्थी विभक्तिः चतुर्थी विभक्तिः गवे गोभ्यां गोभ्यः गवे गोभ्यां गोभ्यः गवे गोभ्यां गोभ्यः पञ्चमी विभक्तिः पञ्चमी विभक्तिः पञ्चमी विभक्तिः गोः गोभ्यां गोभ्यः गोः गोभ्यां गोभ्यः गोः गोभ्यां गोभ्यः षष्ठी विभक्तिः षष्ठी विभक्तिः षष्ठी विभक्तिः गोः गवोः गवां गोः गवोः गवां गोः गवोः गवां सप्तमी विभक्तिः सप्तमी विभक्तिः सप्तमी विभक्तिः गवी गवोः गोषु गवी गवोः गोषु गवी गवोः गोषु संबोधन प्रथमा संबोधन प्रथमा संबोधन प्रथमा हे गौः हे गावौ हे गावः हे गौः हे गावौ हे गावः हे गौः हे गावौ हे गावः औकारान्तः पुल्लिङ्गः ग्लौ शब्दः औकारान्तः पुल्लिङ्गः ग्लौ शब्दः औकारान्तः पुल्लिङ्गः ग्लौ शब्दः प्रथमा विभक्तिः प्रथमा विभक्तिः प्रथमा विभक्तिः ग्लौः ग्लावौ ग्लावः ग्लौः ग्लावौ ग्लावः ग्लौः ग्लावौ ग्लावः द्वितीया विभक्तिः द्वितीया विभक्तिः द्वितीया विभक्तिः ग्लावं ग्लावौ ग्लावः ग्लावं ग्लावौ ग्लावः ग्लावं ग्लावौ ग्लावः तृतीया विभक्तिः तृतीया विभक्तिः तृतीया विभक्तिः ग्लावा ग्लौभ्यां ग्लौभिः ग्लावा ग्लौभ्यां ग्लौभिः ग्लावा ग्लौभ्यां ग्लौभिः चतुर्थी विभक्तिः चतुर्थी विभक्तिः चतुर्थी विभक्तिः ग्लावे ग्लौभ्यां ग्लौभ्यः ग्लावे ग्लौभ्यां ग्लौभ्यः ग्लावे ग्लौभ्यां ग्लौभ्यः पञ्चमी विभक्तिः पञ्चमी विभक्तिः पञ्चमी विभक्तिः ग्लावः ग्लौभ्यां ग्लौभ्यः ग्लावः ग्लौभ्यां ग्लौभ्यः
ग्लावः ग्लौभ्यां ग्लौभ्यः षष्ठी विभक्तिः षष्ठी विभक्तिः षष्ठी विभक्तिः ग्लावः ग्लावोः ग्लावां ग्लावः ग्लावोः ग्लावां ग्लावः ग्लावोः ग्लावां सप्तमी विभक्तिः सप्तमी विभक्तिः सप्तमी विभक्तिः ग्लावी ग्लावोः ग्लौषु ग्लावी ग्लावोः ग्लौषु ग्लावी ग्लावोः ग्लौषु सम्बोधनप्रथमा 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 हे ग्लौः हे ग्लावौ हे ग्लावः हे ग्लौः हे ग्लावौ हे ग्लावः हे ग्लौः हे ग्लावौ हे ग्लावः ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवम् उपास्महे